नमस्कारः। दशमीकक्षायाः मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयाभ्यासस्य घ-भागं पठामः। अस्मिन् भागे द्वन्द्वसमासं पठामः। द्वन्द्वसमासः इत्युक्ते किम्? सर्वपदप्रधानः द्वन्द्वसमासः, अर्थात् यस्मिन् समासे सर्वेषां पदानां क्रियया सह सम्बन्धः भवति सः द्वन्द्वसमासः भवति। यथा रामकृष्णौ इति वाक्यं यथा रामकृष्णौ प्रविश्यतः। रामकृष्णौ प्रविश्यतः इत्यत्र प्रवेशक्रियया सह उभयोः अपि पदयोः सम्बन्धः वर्तते। पश्यन्तु, अत्र रामः कृष्णः च प्रविशतः इत्यत्र रामस्य सम्बन्धः प्रवेशक्रियया सह वर्तते। कृष्णस्य सम्बन्धः अपि प्रवेशक्रियया सह वर्तते। अत्र द्वयोः पदयोः प्रधानत्वम् अस्ति। अतः एव उक्तं सर्वपदप्रधानः द्वन्द्वसमासः इति। द्वन्द्वः इत्युक्ते किम्? द्वन्द्वः इत्युक्ते समूहः। कस्य समूहः? अनेकेषां सुबन्तपदानां समूहः इति। द्वन्द्वसमासस्य द्वौ भेदौ स्तः। इतरेतरद्वन्द्वः, समाहारद्वन्द्वः च। इतरेतरद्वन्द्वः पुनः द्विविधः भवति। द्विपदद्वन्द्वः, बहुपदद्वन्द्वः च इति। द्विपदद्वन्द्वः यथा ईशः च कृष्णः च, ईशकृष्णौ इति। अत्र ईशः कृष्णः च इत्येते द्वे पदे स्तः। अतः द्विपदद्वन्द्वः इति उच्यते। यदा द्वयोः पदयोः प्रयोगः भवति तदा द्विवचनं भवति इति। बहुपदद्वन्द्वः यथा हरिश्च हरश्च गुरुश्च, हरिहरगुरवः इति। अत्र बहूनि पदानि सन्ति, अतः बहुपदद्वन्द्वः इति उच्यते। यदा बहूनां पदानां प्रयोगः भवति तदा बहुवचनं भवति। एवमेव समाहारद्वन्द्वः अपि भवति। समाहारद्वन्द्वः अपि द्विविधः भवति। समाहारः, नित्यसमाहारः च। समाहारद्वन्द्वः सर्वत्र भवति, अर्थात् अत्र इतरेतरद्वन्द्वः अपि भवति। यथा संज्ञा च परिभाषा च अनयोः समाहारः, संज्ञापरिभाषम् इति। अत्र समाहारद्वन्द्वः वर्तते। संज्ञाश्च परिभाषाश्च संज्ञापरिभाषाः इत्यत्र इतरेतरद्वन्द्वः वर्तते। समाहारद्वन्द्वः सदा एकवचने भवति। इतरेतरद्वन्द्वः सदा द्विवचने, बहुवचने च भवति। नित्यसमाहारः प्राणिनाम् अङ्गानां, तुर्यङ्गानां, सेनाङ्गानां, प्राणिवर्ज्यद्रव्यजातिवाचिनां, क्षुद्रजन्तूनां, गवाश्वप्रभृतीनां च समाहारे नित्यसमाहारद्वन्द्वः भवति। यथा पाणी च पादौ च एतेषां समाहारः पाणिपादम् इति। पाणिपादौ च मनुष्यस्य अङ्गानि सन्ति। अतः अत्र नित्यसमाहारद्वन्द्वसमासः भवति। अत्र इतरेतरद्वन्द्वः कदापि न भवति। अधुना एतानि उदाहरणानि पश्यामः। अत्र विग्रहवाक्यानि समस्तपदानि च
प्रदत्तानि सन्ति। ईशः च कृष्णः च ईशकृष्णौ इति। ग्रीष्मः च वसन्तः च शिशिरः च ग्रीष्मवसन्तशिशिराः इति। माता च पिता च मातापितरौ इति। पाणी च पादौ च अनयोः समाहारः पाणिपादम् इति। पश्यन्तु, अत्र सर्वेषु पदेषु च इति पदं दृश्यते खलु। एषः चकारः एव द्वन्द्वसमासस्य द्योतकः वर्तते। द्वन्द्वसमासः च अर्थे समाहारार्थे च भवति। अर्थात् यदि विग्रहवाक्ये च इति शब्दः इतरेतरार्थे इत्युक्ते अन्य आश्रिते अर्थे भवेत् अथवा समाहारः इति शब्दस्य अर्थे भवेत् तर्हि द्वन्द्वसमासः भवति। ईशकृष्णौ ग्रीष्मवसन्तशिशिराः मातापितरौ इत्येतेषु पदेषु च इति अर्थे समासः वर्तते। च इति अर्थे कृतः समासः इतरेतरद्वन्द्वसमासः अपि कथ्यते। पाणिपादम् इति पदे समाहारार्थे द्वन्द्वसमासः वर्तते। पाणी इत्युक्ते हस्तौ। अत्र हस्तयोः पादयोः च समाहारः वर्तते। एवं द्वन्द्वसमासः इतरेतरसमाहारे चार्थे भवति। अस्माभिः ध्यातव्यम् यत् इतरेतरद्वन्द्वे यदि उभयोः पदयोः समासः भवति तदा समस्तपदस्य अन्ते द्विवचनं भवति। यदि अधिकानि पदानि भवन्ति तदा बहुवचनं प्रयुज्यते इति। समाहारद्वन्द्वे द्वयोः पदयोः बहूनां पदानां वा समासः भवति। तदा अपि एकवचनमेव प्रयुज्यते इति। अधुना उपरि दत्तानि उदाहरणानि अनुसृत्य अधः प्रदत्तरिक्तस्थानेषु समस्तपदानि लिखामः। अत्र विग्रहवाक्यानि प्रदत्तानि सन्ति। उपरि अस्माभिः यत् पठितं तत् अनुसृत्य अत्र समस्तपदानि लिखामः। यथा ग्रीष्मः च वसन्तः च शिशिरः च इति विग्रहवाक्यं वर्तते। अत्र च इत्यर्थे समासः अस्ति। चार्थे कः समासः भवति? चार्थे इत्यत्र इतरेतरद्वन्द्वसमासः भवति। अतः अस्य समस्तपदं भवति ग्रीष्मवसन्तशिशिराः इति। रामः च सीता च इति द्वितीयं विग्रहवाक्यं वर्तते। अत्रापि चार्थे समासः वर्तते। अतः अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति रामसीते इति। ग्रीष्मवसन्तशिशिराः इति पदे बहुवचनं वर्तते, परन्तु रामसीते इत्यस्मिन् पदे किमर्थं द्विवचनम्? ग्रीष्मवसन्तशिशिराः इत्यस्मिन् पदे त्रीणि पदानि सन्ति, अतः अत्र बहुवचनं वर्तते। रामसीते इत्यस्मिन् पदे पदद्वयम् अस्ति, अतः अत्र द्विवचनं भवति। एषः नियमः अस्माभिः पूर्वं पठितः अस्ति। इतरेतरद्वन्द्वे यदि द्वयोः पदयोः समासः भवति तदा समस्तपदस्य अन्ते द्विवचनं भवति। यदि अधिकानि पदानि सन्ति तदा बहुवचनं प्रयुज्यते इति। अधुना अग्रिमं विग्रहवाक्यं पठामः। अग्रिमं विग्रहवाक्यं वर्तते फलानि च पुष्पाणि च इति। अत्र समाहारार्थे समासः वर्तते। समाहारार्थे कः समासः भवति? समाहारार्थे समाहारद्वन्द्वः
भवति। अतः अस्य समस्तपदं भवति फलपुष्पम् इति। पशवः च पक्षिणः च इति अग्रिमं विग्रहवाक्यं वर्तते। अत्रापि समाहारार्थे समासः वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति पशुपक्षी इति। पिता च पुत्रः च इति अग्रिमं विग्रहवाक्यं वर्तते। अत्र कस्मिन् अर्थे समासः भवति? अत्र चार्थे समासः भवति। चार्थे कः समासः भवति? चार्थे इतरेतरद्वन्द्वः भवति। अतः अस्य समस्तपदं भवति पिता पुत्रौ इति। अधुना अधोलिखितपद्यांशेषु द्वन्द्वसमस्तपदानि रेखाङ्कितानि कुर्मः। अत्र श्लोकाः प्रदत्ताः सन्ति। एतेषु श्लोकेषु द्वन्द्वसमासस्य समस्तपदानि अपि सन्ति। तानि समस्तपदानि वयं रेखाङ्कितं कुर्मः। प्रथमः श्लोकः वर्तते न गर्वो न दैन्यं न च क्रोधलोभौ विरक्तिः क्षमा शान्ति भक्ति च यत्र। अस्य श्लोकस्य प्रथमभागे क्रोधलोभौ इति पदे द्वन्द्वसमासः वर्तते। अस्य विग्रहवाक्यं भवति क्रोधश्च लोभश्च क्रोधलोभौ इति। द्वितीयभागे एकं पदं वर्तते शान्तिभक्ति इति। अस्मिन् पदे अपि द्वन्द्वसमासः वर्तते। अस्य विग्रहवाक्यं भवति शान्तिश्च भक्तिश्च शान्तिभक्ति इति। अधुना द्वितीयं श्लोकं पठामः। द्वितीयश्लोकः वर्तते काकः कृष्णः पिकः कृष्णः को भेदः पिककाकयोः वसन्तसमये प्राप्ते काकः काकः पिकः पिकः। अस्य श्लोकस्य प्रथमभागस्य पिककाकयोः इति पदे द्वन्द्वसमासः वर्तते। पिककाकयोः इति पदस्य विग्रहवाक्यं किं भवति? पिककाकयोः इति पदस्य विग्रहवाक्यं पिकश्च काकश्च इति भवति। अधुना तृतीयं श्लोकं पठामः। दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चति आशावायुः। अस्य श्लोकस्य प्रथमे भागे शिशिरवसन्तौ इति पदं वर्तते खलु? अस्मिन् पदे द्वन्द्वसमासः वर्तते। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं भवति शिशिरश्च वसन्तश्च इति। अधुना अहं भवतां परीक्षां स्वीकरोमि। अहं प्रश्नान् पृच्छामि। भवन्तः उत्तराणि वदन्तु। प्रथमं वाक्यं रामः च लक्ष्मणः च विश्वामित्रस्य शिष्यौ आस्ताम्। अस्मिन् वाक्ये रामः च लक्ष्मणः च इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किमिति रिक्तस्थाने पूरणीयम् अस्ति। वदन्तु अस्य समस्तपदं किमस्ति? रामलक्ष्मणौ उत रामलक्ष्मणं वा? अस्य समस्तपदं भवति रामलक्ष्मणौ इति। यतोहि अत्र इतरेतरद्वन्द्वः वर्तते। अतः रामलक्ष्मणौ इति रूपं भवति। अधुना वाक्यं भवति रामलक्ष्मणौ विश्वामित्रस्य शिष्यौ आस्ताम् इति। द्वितीयं वाक्यं लक्ष्मणश्च शत्रुघ्नश्च सुमित्रायाः पुत्रौ आस्ताम्। लक्ष्मणश्च शत्रुघ्नश्च इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं लक्ष्मणशत्रुघ्नौ इति। अधुना वाक्यं भवति लक्ष्मणशत्रुघ्नौ
सुमित्रायाः पुत्रौ आस्ताम् इति। तृतीयं वाक्यं नकुलश्च सहदेवश्च माद्र्याः पुत्रौ आस्ताम्। नकुलश्च सहदेवश्च इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति नकुलसहदेवौ इति। अधुना वाक्यम् एवं भवति। नकुलसहदेवौ माद्र्याः पुत्रौ आस्ताम्। चतुर्थं वाक्यं युधिष्ठिरश्च भीमश्च अर्जुनश्च कुन्त्याः पुत्राः आसन्। अस्मिन् वाक्ये युधिष्ठिरश्च भीमश्च अर्जुनश्च इति विग्रहवाक्यं वर्तते। अस्य विग्रहवाक्यस्य समासे कृते सति किं रूपं भवति? अस्य विग्रहवाक्यस्य समासे कृते सति युधिष्ठिरभीमार्जुनाः इति रूपं भवति। अत्रापि इतरेतरयोगद्वन्द्वः वर्तते। अधुना वाक्यं भवति युधिष्ठिरभीमार्जुनाः कुन्त्याः पुत्राः आसन् इति। अस्मिन् पाठे अस्माभिः अधीतं यत् सर्वपदप्रधानः द्वन्द्वसमासः भवति। द्वन्द्वसमासस्य भेदद्वयं भवति। इतरेतरद्वन्द्वः समाहारद्वन्द्वः च। इतरेतरद्वन्द्वे यदि द्वयोः पदयोः समासः भवति तदा समस्तपदस्य अन्ते द्विवचनं भवति। यदि अधिकानि पदानि सन्ति तदा बहुवचनं प्रयुज्यते इति। यथा ग्रीष्मः च वसन्तः च शिशिरः च ग्रीष्मवसन्तशिशिराः इति। समाहारद्वन्द्वे द्वयोः पदयोः बहूनां पदानां वा समासः भवति। तदा अपि एकवचनमेव प्रयुज्यते इति। पाणी च पादौ च पाणिपादम् इति। नित्यसमाहारद्वन्द्वः एतेषां योगे भवति। नित्यसमाहारद्वन्द्वः प्राणिनाम् अङ्गानां, तुर्यङ्गानां, सेनाङ्गानां, प्राणिवर्ज्यद्रव्यजातिवाचिनां, क्षुद्रजन्तूनां, गवाश्वप्रभृतीनां च समाहारे नित्यसमाहारद्वन्द्वः भवति इति। अनेन सह तृतीयाभ्यासस्य पञ्चमः भागः सम्पन्नः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।